अतदुरिताद्यग्निः प्रत्नोशिखामेद्यो अध्वरे च सदाच्च होत नव्यस्य तत्सी स्वाञ्जाग्ने धर्मं विप्रयस्वास्मभ्यङ्गसौभागामाजगस्व गोभिर्दुष्टमयुजोनिषक्तन्तवेन्द्र विष्णो रणुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गेः प्रचोदयात् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वां मृतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वदे श्रीर्मा देवेतु शतां कांसो स्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहो बह्वदे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवतिष्ठामुदारां त्वां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्दमायान्तराजास्तबाह्या अलक्ष्मीः उपेतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धो ददातु मे क्षुत्पिपासामलान्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिञ्च सर्वान् निर्नुत मे गृहात् गन्धद्वारान्तरादर्शान् नित्यपुष्टाङ्गरीशिनी ईश्वरी गो सर्वभूतानां त्वामिहो बह्वदे श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममागोतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मजिश्री श्रयतां यशः कर्धमेन प्रजा भूता महि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तस्निग्धानि जिक्लेतपसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममापः आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममापः तां महाबाह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वा विन्देजं पुरुषानहम् यस्य प्रेतो भूत्वा जुहुयादाद्यमन्महम् श्रियः पञ्चदशरजं च श्रीकामस्य ततं जपेत् आनन्दः कर्तमस्यैव दिक्लेत इति विश्रुताः हृदयस्ते त्रयः पुत्रा स्वयं श्रीरेव देवता पद्मार्णे पद्मपूरो पद्माक्षी पद्मसम्भवेत् त्वं मां भयस्व पद्माक्षी येन सौख्यो लभाम्यहम् अश्वत्था इतगोदादी धनधाजी महातने धर्मे अधिसुतां देवीं सर्वकाम्यार्थसिद्धदेत् पुत्रपौत्रधनं धान्यं हस्तश्वाजा विगोरथम् प्रधानान् भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभा श्रियमैश्वरीं चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मी मुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिबसोमं पिबत वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसोक्तं जपेत् सदा परिषन्तु देवि भावृतिवो अभ्रस्य विद्युतः रोहन्